ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् सप्तचत्वारिंशत्तमम् दशकम् उलूखलबन्धनवर्णनम्। एकदा दधिविमाथकारिणीम् मातरम् समुपसेदिवान् भवान् स्तन्यलोलुपतया निवारयन् अङ्कमेत्यपपिवान् पयोधरौ अर्धपीतकुचकुट्मले त्वयि स्निग्धहासमधुराननाम्बुजे दुग्धमीषदहने परिसृतम् धर्तुमाशु जननी जगामते सामिपीतरसभङ्गसङ्गतक्रोधभारपरिभूतचेतसा मन्थदण्डमुपगृह्य पाटितम् हन्त देवदधिभाजनम् त्वया उच्चलध्वनित मुच्चकैस्तदा सन्निशम्य जननी समादृता त्वद्यशो विसरवद्ददर्श सा सत्य एव दधिविसृतम् क्षितौ वेदमार्गपरिमार्गितम् वृषा त्वामवीक्ष्य परिमार्गयन्त्यसौ सन्ददर्श सुकृतिञ्जुलूखले दीयमाननवनीतमोतवे त्वाम् प्रगृह्य बत भीतिभावनाभासुरानन सरोजमाशु सा रोषरूषितमुखी सखी पुरः बन्धनाय रशनामुपाददे बन्धुमिच्छति यमेव सज्जनः तम् भवन्तमयि बन्धुमिच्छति सा नियुज्य रशनागुणान् बहून् द्व्यङ्गुलो नमखिलम् किलैक्षत विस्मितोत्स्मितसखी जनेक्षिताम् स्विन्न वपुषन्निरीक्ष्यताम् नित्यमुक्तवपुरप्यहो हरे बन्धमेव कृपयान्वमन्यथाः स्थीयताम् चिरमुलूखले खले त्यागता भवनमेव सा यदा प्रागुलूखलबिलान्तरे तदा सर्पिरर्पितमदन्नवास्थिताः यत्यपाशसुगमो विभो भवान् संयतः किमु सपाशयानया एवमादिदिविजैरभिष्टुतः वातनाथ परिपाहि माङ्गदात् इति श्रीमन्नारायणीये उलूखलबन्धनवर्णनम् नाम सप्तचत्वारिंशत्तमम् दशकम् समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते।